ॐ हिरण्यवर्णां हरिणीं सुवर्णरजरस्त्रजां चन्द्राहिरणमयी लक्ष्मीं जातवेदो मवः ताम् आवह जातवेदो लक्ष्मीमनमपगामिनीं यस्यां हिरण्यं विन्देयं गामश्चं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवये श्रीमार्देवीजुषतां कांसोस्मितां हिरण्यप्राकारामर्ध्वाञ्जलन्ति तृक्तान्तपर्यन्तीं पद्मे स्थिता पद्मवर्णा तामीहो पवये श्रियं चन्द्राप्रभासां यशसाज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे मनश्शन्तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैन्तु मा देवः सख कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं समृद्धिं ददातु मे क्षुप्तिपाशमला ज्येष्ठामलक्ष्मीं नाशमायाम्यहम् अभूतिं समृद्धिं सर्वानिर्णुदमे गृहान् गन्धद्वारान् दुरान् धर्षान् नित्यपुष्टां करींषिणीं ईश्वरीं सर्वभूतानां मिहो पवये श्रियं मनसः कामकुतिं वाचः सत्यमशिमहि पशूनां रूपवन्नयश्रीः श्रयता यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं